श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकोनसप्ततितमः सर्गः। एवं विलपमानस्य रावणस्य दुरात्मनः श्रुत्वा शोकाभिभूतस्य त्रिशिरा वाक्यम् अब्रवीत्। एवमेव महावीर्यो हतो नस्तातमध्यमः न तु सत्पुरुषा राजन् विलपन्ति यथा भवान्। नूनं त्रिभुवनास्यापि पर्याप्त स्वमसि प्रभो न कस्मात् प्राकृत इव शोचस्यात्मानमीदृशम्। ब्रह्मदत्तास्ति ते शक्तिः कवचं सायको धनुः सहस्रकरसंयुक्तो रथो मेघस समस्वनः। त्वया सकृद्धि शस्त्रेण विशस्ता देवदानवाः ससर्वायुधसम्पन्नो राघवं शास्तुमर्हसि। कामं तिष्ठ महाराज निर्गमिष्याम्यहं रणे उद्धरिष्यामि ते शत्रून् गरुड पन्नगानिव। शम्बरो देवराजेन नरको विष्णुना यथा तथाद्य शयिता रामो मया युधि निपातितः। श्रुत्वा निःशिरसो वाक्यं रावणे राक्षसाधिपः पुनर्जातमिवात्मानं मन्यते कालचोदितः। श्रुत्वा त्रिशिरसो वाक्यं देवान्तकनरान्तकौ अतिकायश्च तेजस्वी बभूवुर्युद्ध हर्षिताः। ततोऽहमहि अहमित्येवं गर्जन्तो नैरुतर्षभाः। रावणस्य सुता वीरा शक्रतुल्यपराक्रमाः अन्तरिक्षगतो सर्वे मायाविशारदाः। सर्वे त्रिदश दर्पग्नाः सर्वे समरदुर्मदाः सर्वे सुबलसम्पन्नाः सर्वे विस्तीर्णकीर्तयः कीर्तयः सर्वे समरमासाद्य न श्रूयन्ते स्म निर्जिताः। वेदैरपि सगन्धर्वैः सङ्किन्नर महोरगैः सर्वे विदुषो वीराः सर्वे युद्धविशारदाः सर्वे प्रवरविज्ञानाः सर्वे लब्धवरास्तताम्। ततैस्तदा भास्करतुल्यदर्शनैः सुतैर्वृतशत्रुबलश्रियार्दनैः रराज राजा मधवान्यतामरैर्वृतो महादानवदर्पनाशनैः सपुत्रान् सपरिष्वज्य भूषयित्वा च भूषणैः आशीर्भिश्च प्रशस्ताभिः प्रेषयामास वैरणे। युद्धोन्मत्तञ्च भ्रातरौ चापि रावणः रक्षणार्थं कुमाराणां प्रेषयामास संयुगे। तेऽपि वाद्य महात्मानं रावणं लोकरावणम् कृत्वा प्रदक्षिणं चैव महाकाया प्रतस्थिरे। सर्वोपधिभिर् गन्धैश्च समालभ्य महाबलाः निर्जग्मुर्नैरुत श्रेष्ठाः षडेदे युद्धकाङ्क्षिणः। त्रिशिरश्चाप्तिकायश्च देवान्तकनरान्तकौ महोदर महापार्श्वो निर्जग्मुः कालचोदितः। ततः सुदर्शनं नागं नीलं जीमूत सन्निभम् ऐरावतकुले जातं मारुरोह महोदरः। सर्वायुधसमायुक्तस्तूनीभिश्चाप्यलङ्कृतः रराजगजमास्थाय सवितेवास्थ मूर्धनि हयोत्तम समायुक्तं सर्वायुधसमाकुलम् आरुरोह रथश्रेष्ठं त्रिशिरा रावणात्मजः। त्रिशिरा रथमास्थाय वीरराज धनुर्धरः सविद्युत्
ज्वालः सेन्द्र चापैवाम्बुदः किरीटैस्त्रिशिराः शुशुभे स रथोत्तमे हिमवानिव शैलेन्द्रस्त्रिभिः काञ्चन पर्वतैः अतिकायोतितेजस्वी राक्षसेन्द्रसुतस्तदा आरुरोहरतः श्रेष्ठं श्रेष्ठः सर्वधनुष्मताम् सुचक्राक्षं सुसंयुक्तं सानुकर्षं सकुबरं तूणीबाणसनैदीतं प्रासासि परिघाकुलं काशन विचित्रेण किरीटेन विराजता भूषणै शबभौ विमेरुः प्रभाभिरिव भासयन् सरराजरथे तस्मिन् राजसूनुर्महाबलः वृतो नैऋतशार्दूलैः वज्रपाणिरिवामरैः हयमुच्छैश्रवा प्रख्यं श्वेतं कनकभूषणं मनोजवं महा कायं मारुरोह नरातकः गृहीत्वा प्रासमुल्काभं विरराज नरातकः शक्तिमादाय तेजस्वी गुरुशिखिगतो यथा देवान्तकसमादाय परिघं हेमभूषणं परिगृह्य गिरिं दोर्भ्यां वपुर्विष्णोर्विडम्बयन् महापाशो महातेजो गदामादाय वीर्यवान् विरराजगतापाणिः कुबेरैव संयुगे ते प्रतस्तुर्महात्मानो अमरावत्यासुरा इव तान् गजैश्च तुरङ्गैश्च रथैश्चाम्बुदनिस्वनैः अनूत्पेतुर्महात्मानो राक्षसाः प्रवरायुधाः महात्मानः कुमारा सूर्यवर्चसः किरीटिन श्रिया जुष्टा ग्रहादीप्ता इवाम्बरे प्रगृहीता बभौ तेषां वस्त्राणां मावलिः शिवा शरदभ्रप्रतीकाशा हंसा बलिरिवाम्बरे मरणं वापि निश्चित्य शत्रूणां वा पराजयम् इति कृत्वा मतिं वीरा सजग्मुः संयुगातिनः जगर्षुश्च प्रणेदुश्च चिक्षिपुश्चापि सायकान् गृहुश्च महात्मानो निर्याता युद्ध दुर्मदाः क्षेडिता स्फोटिता नाम्बै संचचालेव मेदिनी राक्षसा सिंहनादेश संस्फोटित मिवाम्बरं तेभि निष्क्रम्य मुदिता राक्षसेन्द्र महाबलाः ददृशुर्वानरानीकं समुद्यत शिलानगं हरयोऽपि महात्मानो ददृशु राक्षसं बलं हत्यश्वर रथ संवादं किङ्किणी शततानितं नीलजीमूत सङ्काशं समुद्गत महायुधं दीप्तानल रविप्रख्यै नैरुद्धैः सर्वतोवृतं तद्दृष्ट्वा बलमायातं लब्धलक्षाः प्लवङ्गमाः समुद्यत महाशैला सम्प्रणेदुर्मुहुर्मुहुः अमृष्यमाना रक्षांसि प्रतिनर्दन्त वानराः ततः समुत्कृष्टकरवं निशम्य रक्षोगना वानरयूतपानाम् अमृष्यमाना परहर्षमुग्र महाबला भीमतरं प्रणेदुः ते राक्षसबलं घोरं प्रविश्य हरियूतपाः विचेरुरुद्यतैः शैलैर्नगा शिखरिणो यथा केचिदाकाशमाविश्य केचिद्दुर्व्या प्लवङ्गमाः रक्षसैन्येषु संक्रुद्धा केचिद्रुमशिलायुधाः द्रुमांश विपुलस्कन्धान् गृह्य वानरपुङ्गवाः तद्युद्धम भवद्घोरं रक्षो वानरसङ्कुलम्
चक्रुर्विष्टि वृष्टिमनु अनुपमाम वार्यमानाश हरयो भीम विक्रमाः सिंहनादान् विनेतुश्च रणे राक्षस वानराः शिलाभिश्चूर्णमा चूर्णयामासु यातु दानान् प्लवङ्गमाः निजघ्नुः स युगे क्रुद्धा कवचाभरणावृतान् केचिद्रततामान् वीरान् गजवाजिगतानपि निजघ्नुः सहसा वीरान् यातु दानान् प्लवङ्गमाः शैलशृङ्गान्विताङ्गस्ते विताङ्गास्ते मुष्टिभिर्वान्तलोचनाः चेलुपेतुश्च निदृश्च ततर् राक्षसंयु सपुङ्गवाः राक्षसाशशरैस्तीक्ष्णैर्बिभिदुः कपि कुञ्जरान् शूलमुद्गर खड्गैश्च जघ्नुश प्रासैश्च शक्तिभिः अन्योन्यं पातयामासुः परस्पर जय जयैषिणः रिपुशोनित दिग्दाङ्गास् तत्र वानर राक्षसाः ततः शैलैश खड्गैश्च विसृष्टैर्हरिराक्षसैः मुहूर्तेनावृता भूमिर् अभवत् चोनितौक्षिता विकीर्णैः पर्वताकारे रक्षोभिरभिमार्दिन मार्दितैः आसीद् वसुमती पूर्णा तदा युद्धमदान्वितैः आक्षिप्ताक्षिप्यमानाश भग्नशैलैश्च वानरैः पुनरङ्गैस्तदा चक्रुर्वानरायुद्धमद्भुतं वानरान् वानरैरिव वानरैरेव जघ्नुस्ते नैरुतर्षभाः राक्षसान् राक्षसैरेव जघ्नुस्ते वानरान् अपि आक्षिप्य च शैलान् जघ्नुस्ते राक्षसास्तदा तेषां चाच्छिद्य शस्त्राणि जघ्नु रक्षांसि वानराः निर्जघ्नु शैलशृङ्गैश्च बिभिदुश्च परस्परं सिंहनादान् विनेदुश्च रणे राक्षस वानराः छिन्नवर्मतनुत्राणा राक्षसा वानरैर्हताः रुधिरं प्रसृतास्तत्र रससारमिव द्रुमाः रथेन च रथं चापि वारणेनापि वारणं हयेन च हयं केचिन् निर्जघ्नुर्वानरारणे क्षुर प्रेरैर् क्षुरप्रैरर्ध चन्द्रैश बल्लैश निशितैशरैः राक्षसा वानरेन्द्राणां बिभिदुः पादपांशिलाः विकीर्णा पर्वतास्तैश्च द्रुमश्चिन्नैश्च संयुगे हतैश्च कपिरक्षोभिर्दुर्गमा वसुधा भवन् ते वानरा गर्वितहृष्टचेष्टा सहा सङ्ग्राममासाद्य भयं विमुच्य युद्धं स्म सर्वे सह राक्षसैस्ते नानायुधा शक्रुरधीनसत्त्वाः तस्मिन् प्रवृत्ते तुमुले विमर्दे प्रघृष्यमानेषु वलीमुखेषु निपात्यमानेषु च राक्षसेषु महर्षयो देवगणाश्च नेदुः ततो हयं मारुततुल्यवेगम् आरुह्य शक्तिं निशितं प्रगृह्य नरान्तको वानरसैन्यमुग्रं महार्णवं मीन इवाविवेश स वानरान् सप्तशतानि वीरः प्रासेन दीप्तेन विनिर्बिभेद एकक्षणेनेन्द्र रिपुर्महात्मा जगान सैन्यं हरिपुङ्गवानां
ददृशुष्य महात्मानं हयपृष्ठ प्रतिष्ठितं चरन्तं हरिसैन्येषु विद्याधर महर्षयः सतस्य ददृशे मार्गो मांसशोणित कर्दभः पतितै पर्वताकारैर्वानरैरपि संवृतः यावद्विकमितुं कमितुं बुद्धिं वक्रुः प्लवग पुङ्गवाः तावदेतान् अतिक्रम्य निर्बिभेद नरान्तकः ददाह हरिसैन्यानि वनानीव विभावसुः यावदुत्पाटयामासुर् वृक्षाश्चैलां वनौकसः तावत् प्रासहतापेतुर् वज्रकृता इवाचला ज्वलन्तं प्रासमुद्यम्य खड्गार् खड्गार् मान्ते नरान्तकः दिक्षु सर्वासु बलवान् विचचार नरान्तकः प्रमृद्धन् प्रमृद्गन् सर्वतो युद्धे प्रावृत्काले यथा निलः नशोकं ऋषिर्तुं वीरा न स्थातुं स्पन्दितुं कुतः उत्पपन्तम् उत्पतन्तं स्थितं यान्यं सर्वान् सर्वान् विव्यध वीर्यवान् एकानान्तकल्पेन प्रासानादित्य तेजसा प्रासेनादित्य तेजसा भग्नानि हरिसैन्यानि निपेतुर्धरणीतले वज्रनिष्पेष सदृशं प्रासद्याभिनिपातनं न शोक न शेकुर्न वानरा सोढुं देवेणि दुर्महास्वनं पततां हरिवीराणां रूपाणि प्रचकाशिरे वज्रभिन्ना नाग्रकूटानां शैलानां पततामिव ये तु पूर्वं महात्मानः कुम्भकर्णेन पातिताः ते स्वस्ता वानरश्रेष्ठाः सुग्रीवमुपतस्थिरे प्रेक्षमाना स सुग्रीवो ददृशे हरिवाहिनीं नरान्तकम्पस्त्रां कम्पत्रस्तां विद्रन्वन्तीं यतस्ततः विद्रुतां वाहिनीं दृष्ट्वा सददर्श नरान्तकं गृहीतप्राश्रमायातं हयपृष्ठप्रतिष्ठितं दृष्ट्वा वाच महातेज सुग्रीवो वानराधिपः कुमारमङ्गदं वीरं शक्रतुल्यपराक्रमं गच्छैनं राक्षसं वीरं योऽसौ तुरगम मास्तितैः भक्षयन्तं परबलं क्षिप्रं प्राणैर्वियोजय सभर्तुर्वचनं श्रुत्वा निष्पपातङ्गदस्तता अनीकान् मेघसङ्काशान् दंशुमानिव वीर्यवान् शैलसङ्गातसङ्काशो हरीणामुत्तमोऽङ्गदः रराजङ्गदसन्नद्धः सधातुरिव पर्वतः निरायुधो महातेज केवलं न कदं श्रवान् नरान्तकम् अभिक्रम्य वालिपुत्रो ब्रवीद् वचः तिष्ठ किं प्राकृतैरभिहित प्राकृतैरभिहिर् अभि हरिभिस्त्वं करिष्यसि अस्मिन् वज्र समस्पर्शं प्रासं क्षिप ममोरसि अङ्गदस्य वच श्रुत्वा प्रचुक्रोध नरान्तकः सन्दश्य दशनैरोष्टं निःश्वस्य च भुजङ्गवत् अभिगम्याङ्गदं क्रुद्धो वालिपुत्रं नरान्तकः प्रासमाविद्य तदाङ्गदाय समुज्ज्वलन्तं सहसोत्ससर्ज स वालिपुत्रो रसि वज्रकल्पे बभूव भग्नो न्यपतश्च न्यपतश्च भूमौ तं प्रासमालोक्य तदा विभग्नं सुपर्ण कृत्तोरगवीर्य गवीर्यकल्पम् तलं समुद्यम्य स वालिपुत्रस्तुरङ्गमस्याभिजगानमूर्ध्नि निमग्रपादः स्फुटिताक्षितारो
निष्क्रांत जिह्वोचल सन्निकाषः सतस्य वाजी निपपात भूमौ तल प्रहारेण विकीर्ण मूर्धा नरान्तक क्रोधवशं जगाम हतन्तु रङ्गं प्रतिमं प्रतितं समीक्ष्य समुष्टिमुद्यम्य महाप्रभावो जगान शीशे युधिवालि पुत्रम् अतांगदो मुष्टि विशीर्ण मूर्धा सुस्राव तीव्रम रुधिरम वृषोष्णम मुहुर्विज विजज्वाल मुमोह चापि संज्ञां समासाद्य विशिष विशिष्मये च अतांगदो मृत्यु समान वेगम संवर्त्य मुष्टिम गिरिशृंग कल्पम निपातयामास तदा महात्मा नरांतकस्योर शिवालि पुत्र समुष्टि निर्भिन्न निमग्न वक्षा ज्वाला वमन शोणित दिग्ध दिग्धगात्र नरांतको भूमितले पपात यता चलो वज्र निपात भग्न तथातरीक्षे त्रिदशोत्तमानां वनौकसां चैव महाप्रनाद बभूव तस्मिन् निहते ग्रहि वीर्ये नरांतके वालिसुतेन संख्ये अब अभंग अभंग अभांगदो राम मनस्प्रहर्षम् सुदुष्करं तं कृतवान् हि विक्रमं विक्रमं विशिष्मये सोप्यत भीमकर्मा पुनश्च युद्धे स बभूव हर्षितः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकोनसप्ततितमः सर्गः।